रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादि गुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। ఓం శ్రీ మహాలక్ష్మీ నమః. లక్ష్మీం క్షీరసముద్రరాజతనయాం శ్రీమన్ లక్ష్మీం క్షీరసముద్రరాజతనయాం శ్రీరంగదామేశ్వరీ தாசீபூத சமஸ்த தேவ வனிதாம் லோகைக தீபாங்குராம் என்று அந்த திருச்சானூர் தாயாரை செவித்துக்கொண்டு இன்றைய கல்யாண உற்சவத்தின் நேரடி ஒளிபரப்பின் வர்ணனையாளர் திருமதி ஏ அருணா. பாஞ்சராத்திர ஆகம விதிமுறைப்படி ஆரம்பமாகிய திருக்கல்யாண மகோத்சவத்திலே சங்கல்ப மந்திரங்களை தொடர்ந்து இப்பொழுது சேனா முதலி எனப்படும் அந்த விஸ்வக்சேனருக்கு ஆராதனை செய்ய உள்ளார் அர்ச்சக சுவாமி. விஸ்வக்சேன ஆராதனை சுத்தி புண்ணிய வாசனத்துடன் ஆரம்பமாகிய திருக்கல்யாண மகோத்சவத்திலே சித்திரை மாதம் இன்று 3வது நாள், பூசம் நட்சத்திரம், அஷ்டமி திதியுடன் கூடிய செவ்வாய்க்கிழமை. விசேஷமான இந்த நன்னாளிலே பகவான் ஸ்ரீனிவாசன் தாயாரை திருமணம் செய்து கொள்ளுகிறார். ब्रह्मतेन पुनीमहे उभाभ्यां देवसविदः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागातो यस्यै पप्पेस्तनवो भीतपृष्ठाः तया वदन्तस्तथमाद्येषु वयग्स्यामपतयोरहीणां वैश्वानरोरश्मिभिर्मा पुनातो वात प्राणेने शिरोमजोभूः द्यावा पृथिवी पयसापयोभिः ऋतावरे यज्ञिये मा पुनीतां बृहद्भिस्सवेदस्त्रुभिः वरसिष्ठैर्देवमन्मभिः अग्ने दक्षये पुनाहिमायन देवा पुनता एनापो दिव्यङ्गतः तेन दिव्येन ब्रह्मणायदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगण्डसं सर्वगं सपूतमस्नाति स्वधितं मातरिस्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगण्डसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधुदकं पावमाने स्वस्त्येनेः सुदुगाहि पयस्वतीः ऋषिभिः सम्भृतोरतः ब्राह्मणे मृदकं हितं पावमानेर्दिशन्तु नः इमं लोकमधो अमुकामान् समर्थयन्तु नः देवीर्देवैः समावृताः पवमाने स्वस्त्यनेः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतोरतः ब्राह्मणे मृदकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पवमान्यप्रणन्तु मा प्राजापत्यं पवित्रम् शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्य नीति सह मा पुनातु सोमस्वस्त्यावरुणः समीक्ष्या आयमो राजा प्रवृणाभिः पुनातु मा जातवेद मूर्जयन्त्या पुनातु भूर्भुवस्वः तच्छञ्जोरावृणीमहे गातुं जिज्ञाया गातुं जिज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगादभिर्जं जन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिश्शान्तिश्शान्तिः. भवन्तु पीतजे सिञ्जोरभिस्रावन्तु नः ॐ अन्ताकाय मृत्युवे नमः प्राणापानाय हते रमन्तां यहायमस्तपुरुषः सहासो नासोर्यस्य भागे अमृतस्य लोके
उदेनं भगो अग्रभीदुदेनं सोमो अंशुमान् उदेनं मरुतो देवावन्द्राग्ने स्वस्तजे इहते सूर्यः प्राणयः योर्हते मनाः उत्वा निरुच्याः पादेभ्यो देव्या वाचा भारामसि उत्क्रामातः पुरुषमावापत्था मृत्यो पट्वी सममञ्चमानः माच्छित्था अस्मालोकादग्ने सूर्यस्य सन्दृशाः तुभ्यं वादपवतां मातरिस्तादुभ्यं वर्षन्तु मृतान्यापाः सूर्यस्ते सन्दापादित्वां मृत्युर्दायतां मा प्रमेस्थाः ज्ञानन्ते पुरुषणावयानं जीवादन्ते दक्षातादिं कृणोमि आहिरो हे मम मृतं सुखं रथमधजर्विदधमावादासि माते मनस्तत्र गान्मातरो भून्मा जीवेभ्य प्रमादो मानोगा पितरोरं विश्वे देवाभिरक्षन्तु त्वयः मा गता नामादिदीर्घायेरेन्द्रपरावतम् आरोहतमासो ज्योतिरेच्चाते हस्तोरभामहे श्यामश्च त्वामासबलश्च प्रेरितो यमश्च जोपाधिरक्षी स्वानौ अर्वाङ्गे हिमाविदीर्घ्यो मात्राधिष्ठः पराङ्मनाः मैतं बन्धामनुगाधूमेन पूर्वं नेथतं ब्रावीमि तमा एतत्पुरुषमा प्रबद्धा भयं परस्तादभायन्ते अर्वाक् रक्षन्तत्वाग्नयोजे अप्स्वाहन्ता रक्षातत्त्वं मनुष्याहायमिन्धते वैश्वानरो रक्षो जहतवे विद्युता सह मात्वा क्रव्यादभिमं सारात् सङ्गासगाच्चरं रक्षातत्वाद्यो रक्षादपृथिवी सूर्यश्चत्वा रक्षातां चन्द्रमाश्च अन्तरिक्षं रक्षतु देवहेत्याः बोधश्चत्वा प्रतिबोधश्च रक्षतामस्वप्नश्चत्वा नवद्राणश्च रक्षतां गोपायंश्चत्वा जागृतिश्च रक्षतां ते त्वा रक्षन्तु ते त्वा गोपायन्तु तेभ्यो नमस्तेभ्यः स्वाहा जीवेभ्यस्त्वा समुद्रे वायुरिन्द्रो धातु समितां त्रायामाणः जीवेभ्यस्त्वा समुद्रे वायुरिन्द्रो धातु समिता त्रायामाणः मात्वा प्राणो बलं हासीदसं तेन पयामसि मात्वा जम्भः संहानर्मातमो विधन्मा जिह्वा बर्हिः प्रा मयुः कथा स्याः उत्वा आदित्यावसावो भरन्तु इन्द्राग्ने स्वस्तजे इहते सूर्यः प्राणयः यो रहते मनाः उत्वा निरुच्याः पादेभ्यो देव्या वाचा भारामसि उत्क्राम उत्वा मृत्योरोटाधे सोमाराग्निरपि परन् अयं ते एव इहैवास्त्वयं मामुत्रागाजतः इमं सहस्रावीर्येण मृत्योरुत्वा आरयामसि उत्वा मृत्योरापि परं सन्धामन्तु वै उत्वा मृत्योरापि परं सन्धामन्तु वयोधसाः मात्वा व्यस्तकेस्योः मात्वा घरुदोरदन् आह आर्षमपेदन्त्वा पुनराघा पुनर्णवः सर्वाङ्गसर्वं ते चक्षुः सर्वमायुश्चिते विदं व्यावात्ते ज्योतिर्भूतपत्तमो अक्रमेत् अपत्वन् नृत्यं निररोधमुपयक्ष्पुण्डितध्वसीम् आराभस्वे मामृतस्य सृष्टिमच्छिद्यमाना जरदश्चिरस्तु ते असन्त आजु पुनराभारामोपाघा मा प्रमेस्थाः श्रीपातान् ज्योतिरभ्ये सर्वाङ्गात्वा आहरामि शतशा आरदायाम् अपमञ्चन्त्युपासनसस्तिन्द्राखीय आयुप्रतरं ते दधामि वातात्ते प्राणमाविदं सूर्याच्चक्षुरहन्तवं यस्ते मनेतुभ्या आरयामि संवित्स्वाङ्गैर्वदा जिह्वयालापन्ने प्राणेन त्वाद्युपदां चतुष्पदामग्निमेव जातमभिसन्धामामि नमस्ते मृत्योचक्षुषे नमः प्राणायाते करम् अयं जीव तमामृतेवं समीरयामसि ऋणाम्यस्येभेजं मृत्यो मा पुरुषं वधीः जीवलान्नाघारिणान् जीवन्ते मोटाधीमहं त्रायमाणां सहामानां सहस्वतीभिः वेस्मा आरिष्टता आदये अधिब्रूहि मारावधा सृजेवं तवैव सन् सर्वाहाया इहास्तु भवा सर्वो मृणतं शर्मा यच्छतमपसिद्ध्यादिरितं धत्तमायोः अस्मै मृत्यो अधिब्रूहि मन्दाय स्वोदितो होयमेतु अरिष्टः सर्वाङ्गसुसृज्जरसा सितः आयन आत्मना भुजामश्नुतां देवानां हेतिः परित्वा वृणक्तु पारयामित्वारजासा
उत्वा मृत्योरापीपरम् आराधज्ञं कव्यादं निरोहं जीवाता वेते परिधिं दाधामि यत्ते नियानं दशमृत्यो अनवधर्ष्यं पाथ इमं तस्मात् रक्षन्तो ब्रह्मा अस्मे वर्मा गृह्मसि ऋणामे ते प्राणापानो जरां मृत्युं दीर्घमायुस्वस्ति वैवस्वतेन प्रहेतान्यवधूतां तरतोपासेधामि सर्वान् आराधरातिर्निरोधिं परोग्राहिं कव्यादपिशाचान् रक्षो इत्सर्वं दुर्भूतं तत्तमा इवापाहन्मसि अग्नेस्ते प्राणमृतादायुष्मतो वन्वे जातवे एतसः अधानरिष्या अमृतस्तजोरसस्तत्ते गृणामि तदुते समृज्यतां स्वेते स्तां द्यावा पृथिवी आसन्तापे आभिश्रियो सन्ते सूर्य आतापतु संवातो वादते हृदि शिवा अभिक्षारं दत्वापो दिव्यापयस्वतीः शिवास्ते सन्तोषाधय उत्वा आहारमधारश्चाप्तारां पृथिवीमभि तत्र त्वाच्चो रक्षतां सूर्याचन्द्रमसा बुभा यत्ते वासपरिधानं जान्नि विङ्गृणोषे त्वं शिवन्ते एतन्वे एतत् कृण्मस्तं स्पर्शे दूक्ष्णमस्तु ते यत्क्षरेण मर्तया तासु तेजसा वप्तावपासके सस्मश्रु शुभं मुखं मान आयुप्रमोषेः शिवो ते एस्तां व्रीहि यवा बलासा वादो मधु एतो यक्षं विबाधेते एतो मुञ्चतो अम्हासः यदस्नासि यत्पिबासि धान्यं कृष्यापयाः यदाद्याहं यदा नाद्यं दर्वन्ते अन्नामविडिङ्गृणोमि अह्ने चत्वारात्राये शोभाभ्यां परिदद्मति अराजेभ्यो जिघत्सुभ्या इमं मे परिरक्षतां सुतन्ते युतं हायनान् द्वे युगे त्रीणि चत्वारि कृण्मः इन्द्राग्ने विश्वे देवास्तेनो मन्यन्तां मह्रोणीयमानाः सरदे त्वा हेमन्ताय वसन्ताय ग्रीष्माय परिदद्मति वर्षाणि तुभ्यं श्वानानि एषवर्धन्त ओषाधीः मृत्युरे एसे द्विपदां मृत्युरे एसे चतुष्पदां तस्मात् त्वां मृत्योर्गोपाते रुद्भारामि समाबिभेः सोरिश्चनमारिष्यसि माबिभेः न वै तत्र म्रियन्ते नो यञ्च धमन्तमाहं सर्वो वै तत्र जीवति गौरस्वः पुरुषः पशुः यत्रेदं ब्रह्म क्रियते परिधिर्जीवनायकं परित्वा पादसमानेभ्योऽभिचारात् सबन्धुभ्यः अमं निर्भवामृतोऽति जीवो माते एहा शिशुरस वस्यरीरं ये मृत्युव एकाशतं जानाष्ट्रादितार्याः मुञ्चन्तु तस्मात् त्वां देव अग्नेर्वै स्वानरादधि अग्नेश्चरेरमजिपारयिष्णो रक्षोहाति सपत्नः अधो अमीव चादानः पूतुर्दुर्नामाभेषजं रक्षोहणं वाजिनमाजिघर्मि मित्रं रधिष्ठमुपायामि शर्म सुजा आनो अग्निकृतभिस्तमिद्धस्तनो दिवादरिडप्पातनक्तम् अयोदं स्ट्रो अर्चिता आयातधानानुपस्पृश जातवेदस्तमिद्धः आजिह्वया मूरा देवान्दवस्तक्रव्यादो पृष्ट्वापि धत्श्वासन् उभो भाजा विन्नुपाथे हिदं स्ट्रौषं तस्य जानो वारं परञ्च उदान्तरिक्षे परे याख्यग्नेयं भैस्तन्धे एच्यभियातधानान् अग्ने तुजं जातुधानस्य भिन्दी हिंस्रास्य निरहरासाहत्वेनं हरासाहन्त्वेनं प्रपर्वाणि जातवेदस्तृणैः द्रव्यात्वा विष्णुर्विजयनोत्वेनं एत्रेदानीं प्रस्याश जातवेदस्तिष्ठं तमग्न उत वाचरन्तम् उदान्तरिक्षे पतन्तं जातुधानं तमस्ता विद्यसर्वाचनः यज्ञेरिषो सन्नमानो अग्ने वाचासल्याौ अशनीभिर्दिहानः ताभिर्विद्यहृदाये जातधानान् प्रतीचो बाहून् प्रतिभङ्घेताम् उतारब्धाञ्जलिः जातवेद उतारे बाणां नृत्यभिर्जातधानान् अग्ने पूर्वो निजाहिसोऽसो जान आमादः श्विङ्कास्तमादन्तेनेहिम् इह प्रब्रूह्यतमस्तो अग्नेयात् इह प्रब्रूह्यतमस्तो अग्नेयात् तथा नो यदं कृणोति तमाराभस्तु समिधा आयविस्तुनचक्षासश्चक्षुषेरन्धयेन तीक्ष्णेन आग्ने चक्षुषारक्षयज्ञं प्राञ्चं वसुभ्यः प्रणाय प्रचेतः
శంసం రక్షాంసి విశోజానం మాత్వా ఆదభంజాతధానాన్రజక్షః రజక్షారక్ష పరేవస్య విక్షదశ్చత్రేణి ప్రదేశణేశ్చగ్రా తృణంబసా ఆనా సుమనా సస్తుమధాస్మభ్యం సహ వీరన్రైందాః ఇంసం రక్షాంసి విశోజానం మాత్వా ఆదభంజాతధానాన్రజక్షః ఇంసం రక్షాంసి విశోజానం మాత్వా ఆదభంజాతధానాన్రజక్షః నృజక్షారక్ష పరేపస్య విక్షదశ్చత్రేణి ప్రదేశృణేశ్చగ్రా తృణంబసా ఆనా సుమనా తుర్యాదధాన ప్రసీతందయే తుర్యోగ్నే అనుతే నహంతి తమర్చిషా స్ఫూర్జయన్ జాతవేదస్తమక్షమేణం గృహ్ణతేన యుంధి యదగ్నే అద్య మిథునసపాతో యద్వాచ సృష్టం జనేందరేభాః మంగళమనాసస్తరవ్యాః యాదయ ఆవ్యహృదాయ యాతధానాన్ పరాస్నేహితపాదాయ యాతధానాన్ పరాగ్నేరక్షోహరాజాతృణేః పరార్చితా మూరా దేవాన్ శృణేః పరాశుద్రభస్సోసోదతస్తృణేః పరాజ్యదేవావృజనం శ్రోణन्तు ప్రత్యగేనం శపథా ఆయందు స్రష్టాః వాచాస్తేనం దరావృచ్ఛన్మన్మన్ విశ్వసేతు ప్రసేతం జాతుధానాః యప్పౌరోషేణ క్రవిడా సమంతేయో అశ్వేన పశునా యాతుధానాః యో అజ్ఞాయాభరాదిక్షీరమగ్నే తేనాం శేరర్షాణి హరసాపే వృశ్చ విషంగవాం జాతుధానా భరంతామావృశ్చంతామదేతయే దురేవాః పరేణాం దేవస్సావితా దాదాతు పరా భాగమూటాధీనాం జయంతాం సంవత్సరేణం వజ ఉశ్రియాయ తస్య మాసే జాతుధానో నృజక్షః నృజక్షారక్ష పరే ద్విజోషామగ్నేయ తమస్ శాంతం ప్రత్యంజాత్ మర్చితా విద్యమర్మాణి సనాదగ్నే మృణతయాతుధానాన్నత్వా రక్షాంసి కృతానాసుజిజ్ఞుః సహమోరార్ణోదః క్రవ్యాదో మాతే హేత్యాం వృక్షత దైవ్యాయాః తన్నో అగ్నే అధరాదో దక్తస్తుం పశ్చాతత రక్షా పురస్తాద్ ప్రదిత్యేతే అజరాజస్తభిష్ఠ అఘసంసం శోషోచితో దహन्तు పశ్చాత్ పురస్తాద్ దరాజతోత్తరాత్ కవికావ్యేన పరిపాక్యగ్నే సఖా సఖా ఆయమజరోజరిమ్నే అగ్నే మర్తాం అమర్త్యస్త్వన్నాహం తదగ్నే చక్షుప్రతిథేహి రేభేత భారజోయేన పశ్యాసి యాతుధానాన్ అధర్వపజ్యోతే చాదైవ్యేన సత్యం ధూర్వంతమచితన్యోడ పరిత్వాగ్నే పరం వయం విప్రం సహస్య ధీమహి నిషద్వర్ణం దివే దేవే హంతారం భంగురావాదః విషేణ భంగురావాద ప్రతిస్మ రక్షసో జిహి అగ్నే తిగ్మేన శోషితా తపోరగ్రాభిరర్చిభిః విద్యోతేనా బృహతా భాతిజ్ఞరావిర్విశ్వాని కృణుతే మహిత్వా ప్రాదేవేర్మయా సాహదే ధురే భాస్తతే ఏతే శృంగే రక్షోభ్యో వినిక్ష్వే ఏతే శృంగే అజరే జాతవేదస్తిగ్మహే ఏతే బ్రహ్మా సంసితే తాభ్యాం దురహార్ద మభిదాసంతం కిమేదినం ప్రత్యంజామర్చిషా జాతవేదో వినిక్ష్వా అగ్నిరక్షాం సుసేధతి శుక్రసో చిరమర్చః సుజిహ్పావక ఈడ్యాః ఇంద్రాసో మాతపాతం రక్ష అబ్జుతన్యర్పయతం వృషణాతమో వృథాః పరాశ్రీతమజితోన్యోటతం హతన్నుతే ధామ్నసేసీతమత్రిణాః ఇంద్రాసో మసమఖసం సమభ్యా ఆఖింతపర్యేస్తు చరురగ్నిమా ఇవ బ్రహ్మద్వితే క్రవ్యాదే ఘోరచక్షుతే ద్వేటో సత్తమన భాజింకే మీదనే ఇంద్రాసో మా దుష్కృతో భవ్రే అంతరానారంభణేతమాసి ప్రవిధ్యతం యతో నైటాం పునరేకశ్చనోదే తద్వామత్తుదః సేవన్నుమచ్చావాహం ఇంద్రాసో మా వర్తజాతం దివోపథం తం పృథివ్యా అఘసం శాయతర్హాణం ఉత్తక్షతం స్వర్యాహం పర్వాదేభ్యో ఏన రక్షో వావృధారణ్యజోర్వాధా ఇంద్రాసో మా వర్తజాతం దివోపథం తం పృథివ్యా అఘసం శాయతర్హాణం ఇంద్రాసో మా వర్తజాతం దివస్పరయజ్ఞ తప్తేభిర్యుం
शिवमस्माहन्मुखिः तवर्णपथेभिरजरेभिरत्रिणो निपर्षाने विद्युतं जन्तुस्वरम् इन्द्रासो मापरे वां भूतु विश्वता इयं मतिकक्ष्या स्वे एव वाजिनाम् यां वां होत्रां परिहिनोमि मेधये मां ब्रह्माणि नृपति इव जिन्वतम् प्रतिस्मरेधां तुजिजित्भिरेवैर्हदन्ध्रो रक्षसो भङ्गुरवादः इन्द्रासो मा दुष्कृते मा सुखं भूत्यो मा कदाचिदभिदाचातिद्रुः यो मा पाके नमना चाचरं तमभिचष्टे अनुतेभिर्वचोभिः आपायव काचना सङ्गृभीता असन्नस्त्वासात इन्द्रभक्ता ये पाकसंसंविहरन्त एवैर्येव भद्रं दूषयन्ति स्वधाभिः अहाजे भातान् प्रददात सोम आवादधात निरनुतेरुपस्थे यो नरसन्दिप्सादि विद्वा अग्ने अश्वानाङ्गवां दस्तनूनां रिपुष्टेनस्ते जगृदभ्रमे दुर्डहीयतां तन्वाहतना च परस्सो अस्तु तन्वाहतना च तिस्रा पृथिवीरथो अस्तु विश्वाः प्रतिष्ठितेसो अस्य ते पादयो मादिपादप्सादयस्य नक्तं सुविज्ञानं चैकदृशे जनाय सत्या सत्यवचासे पस्पृधाते तयोर्यत् सत्यं जाधरद्रुजे यस्तदित्सोमो प्रतिहन्त्यासाते अवावतोमो वृजनं हि नोदनक्षत्रियं विधया धारयन्तं हन्त्यरक्षो हन्त्या सद्वदन्तमुभाविन्दश्च प्रसीतौ सजाते यदि वाहमनो तदेवो अस्तु मोघं वा देवां अप्यूहे अग्ने तमस्मभ्यं जातवेदो हृणीते द्रोघवाचस्ते निररुधं साचिन्ताम् अद्यामूनि यदि या तथा नो अस्मीति वायुस्ततपपूरुषस्य अथा सवीरैर्दशभिर्वियो यायो मामोघं जातु धानेत्याह यो मायातं जातु धानेत्याह यो वा रक्षासुजेरस्मेत्याह इन्द्रस्तं हन्तु महतावधेन विश्वस्य जन्तोराधमस्मादेश्च प्रजाजगाति खर्गले एव नक्तमपद्रुस्तन्वाहं गुहामनं वप्रमाणतमवसापादेश्चग्रावानोऽग्निन्तरक्षसा उपब्दैः युधिष्ठिद्धं मरुतो विक्ष्वेः इच्छता गुरुभायता रक्षसस्तम्भे नश्चन वयो ये भूत्वापदयन्ति नक्तभिर्ये वारिपोदधिरे देवे अध्वरे प्रवर्तय दिवोत्मानमिन्द्रसोमासितं मघवन् संसे साथी प्राक्तो अपाक्तो अधरादो दक्तो गोभिजाहि रक्षस पर्वातेन एतवत्ये पादयन्ति स्वजातव इन्द्रं दिप्सन्ति दिप्सबोधाभ्यं तदे एते धक्लपितोनेभ्यो वदन्नूनं द्रोजदशनं जातु मध्याः इन्द्रो जातो नामा भवत्पराधरोः विर्मथीन मभ्याः विवासताम् अभीतु शक्रपारसुर्यधावनं पात्रे एव भिन्दन् सतयेतु रक्षसाः उलोकयातं सुलोकायातं जहिस्वजातमुदकोकायातं सुवर्णजातमुदगृध्रायातं दृढदे एव प्रमृण्ण रक्षा इन्द्र मानो रक्षो अभिलज्ञातु मा वदपो छन्तु मिथुना एके मेदिनाः पृथिवीर पार्थिवात्मात्तुं हासोऽन्तरिक्षं दिव्यात्मात् तस्मान् इन्द्राजहि पुमान् सुञ्जातु धानामुदस्त्रियं मायया सादानां विग्रे एव सोमूरा देवार्जन्तु माते द्रोसंसूर्यानुक्षेन्द्रश्च सोमजागृतं रक्षोऽभ्यो वधमस्य तमसनं यातु मध्याः अयं प्रातिसरो मणिर्वीरो वीराया बध्यते वीर्यावान् सपत्नः सूरा वीरपरिपाणः सुमङ्गलाः अयं मणिस्सापत्नः सवीरसहस्वान् वाचेतः मान उग्रः प्रत्यकृत्या दोषयन्नेति वीरः अनेनेन्द्रो मणिना वृत्रमाहन्नेनासुरान् परा भावयन्मनेति अनेन आजेद्यावा पृथिवी उभे इमे अनेन आजेद् प्रतिशश्चतुस्रः अयं साक्ष्यो मणिप्रादे वर्तप्रातिसरः ओजस्वान्मृधवदेतो अस्मान् पाद् सर्वताः तदग्निरा आह तदोम आह बृहस्पतिस्तविता तदिन्द्राः ते मे देवा पुरोहिता प्रदेजे कृत्या प्राति सरैराजन्तु ते मे देवा पुरोहिता प्रदेजे कृत्या प्राति सरैराजन्तु
ये श्राक्यं मणिं जनावर्माणि कृण्वते एते सदा सदायतो यज्ञं देवेषु यच्छतः अतन्सामयदप्राक्षं हविरोजो यजुर्बलम् ये श्राक्यं मणिं जनावर्माणि कृण्वते एते सदा सदायतो यज्ञं देवेषु यच्छतः ये श्राक्यं मणिं जनावर्माणि कृण्वते सूर्या इव दिवा मारुष्य विकृत्या बाधदेवसे श्राक्येन मणिर्षेणेव मनीषिणा अदेशं दर्वा अप्रदानामृतो हन्मिरक्षसाः या कृत्या आङ्गिरसेरया कृत्या स्वयंकृता यावोचान्येभिः प्राभूताः उभयेस्ताः परावन्तपरावतो न भातिं नाव्याहते अस्मै मणिं वर्मा पद्यन्तु देवा इन्द्रो विष्णुस्तपिता रुद्रो अग्निः प्रजापातिः परमेष्ठे विराण्वै स्वानरऋषायश्च सर्वे उत्तमो अस्योटाधीनामनुष्पाण्डिकादामिव व्याघ्रस्वपादामिव यमैक्षामावेदामतं प्रातस्पसा नमन्तीदं सेद्व्याघ्रो भावत्यथो सिंहो अथो वृषा अथो असपत्तकर्षा नो यो बिभर्ति मां मणिं नैनं झञ्झप्सरसो न गन्धर्वानमर्त्याः सर्वासो विराजति यो बिभर्त्येवं मणिं कस्य पस्तामादृतकस्य पस्ता समयेरेत् अभिभस्तेन्द्रो मानुषे बिभ्रत्संश्रेष्ठिणे एजेत् मणिं सहस्रावेरिं वर्मा देवा कृणुतं स्ताभिर्यस्ता दीक्षाभिर्यज्ञेर्यस्तादिघां सदे प्रत्यक्त्वमिन्द्रतञ्जाहि वज्रेण सतपर्वणम् अयमित्वे प्रादे वर्त ओजस्वान् सञ्जयो मणिः प्रजान्धरञ्जरक्षतु प्रेपाणस्सु मङ्गलाः असपत्तन्नो धरादासपत्तन्न उत्तरात् इन्द्रादपत्तन्न पश्चात् ज्योतिःसूरपुरस्कृतिः वर्मा मेद्या वा पृथिवी वर्मा हरवर्म सूर्याः वर्मा म इन्द्रश्चाग्निश्च वर्मा धाता धातुते ऐन्द्राग्निं वर्मा बहुलं निदुग्रं विश्वे देवानातिविध्यन्ति सर्वे तन्मे तन्वन्त्रायतां सर्वतो बृहदायुष्मान् जरदश्चर्यथानि आमा आरक्षद्देव मणिर्मच्च आरिष्टदातये इमं मेदिमाभिसंविशद्धं तनूपानं त्रिवरूथ मोजासे अस्मिन्निन्द्रो निदाधातु नृम्णमिमं देवासो अभिसंविशद्धं दीर्घायुत्वाय शतशारदायुष्मान् जरदश्चर्यथासात् स्वस्तिदा विसाम्पदर्वृत्रः विमृधोपसि इन्द्रो बध्नते मणिञ्जीगीवाौ अपाराजितः सोमप अभयङ्करो वृषां सत्त्वा आरक्षत सर्वतो दिवानक्तञ्च विश्वताः वाजस्य नो प्रासवे मातरं महे मदे दिन्नामवचसा करामहे यस्यामिदं विश्वं भुवनमा विवेशतस्यान्नो देवस्य विदा धर्मासाविषके विश्वे अद्य मरुतो विश्वा ऊते विश्वे भवन्त्वग्नय समेद्धाः विश्वे न देवा अवसागमन्तु विश्वमस्तु द्रवेणं वाजो अस्मे वाजो न सप्त प्रतिशश्चतस्रो वा परावतः वाजो नो विश्वेर्देवैर्धनसाता इहावतो वाजो नो अद्य प्रसोपादिदानं वाजो देवा ऋतुभिः कल्पयाति वाजो हिमा सर्वा वेरञ्चकार सर्वा आसा वाजपतिर्भवेयम् वाजः पुरस्तादुतमध्यतो नो वाजो देवान् हविषा वर्धयाति वाजो हिमा सर्वा वेरञ्चकार विश्वा आशा वाजपतिर्जयेयम् सम्मासृजामि पयसा पृथिव्या सम्मासृजाम्यद्भिरोषधिभिः सोऽहं वाजज्ञसनयमग्ने पयः पृथिव्यां पय ओषधेषु पयोऽध्यन्तरिक्षे पयोऽधोः पयस्वते प्रदेशस्सन्त्वमह्यम् देवस्य त्वा सवितुः प्रासवेश्विनो
बाहुभ्यां पोष्णहस्ताभ्याम् सरस्वत्यै वाचोऽयन्त्रेणाग्न्या साम्राज्येन विषञ्जामि ऋतधामाग्न्यर्गं धर्मः तस्यौषधयोऽप्सरसो मुदो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्य स्वाहा सज्ञाहितो विश्वसा मासौर्यो गन्धर्वः तस्य मरेजयोऽप्सरस आयुवो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्य स्वाहा सुषुम्न सूर्यरश्मिश्चन्द्रमा गन्धर्वः तस्य नक्षत्राण्यप्सरसोऽभ्यकुरयो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्य स्वाहा ऋषिरो विश्वव्यजावातो गन्धर्वः तस्यापो अप्सरसवोर्जो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्य स्वाहा भुजस्वपर्णो यज्ञो गन्धर्वः तस्य दक्षिण अप्सरसस्तावानाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्य स्वाहा प्रजापतिर्विश्वकर्मा मनो गन्धर्वः तस्य ऋक्सामान्यप्सरस एष्टयो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्य स्वाहा स नो भुवनस्य पते प्रजापते यस्य त उपरि गृह यस्य वेहा अस्मै ब्रह्मणेऽस्मै क्षत्राय महिषर्म यच्छ स्वाहा समुद्रोऽसि नभस्वानार्द्रदानो शम्भो मायो भोरभिमावाहि स्वाहा मारुतोऽसि मरुताङ्गणशम्भोर्मायो भोरभिमावाहि स्वाहा अवस्योरसि दुवस्वाञ्छम्भोर्मायो भोरभिमावाहि स्वाहा यास्ते अग्ने सौर्ये रुचो दिवा मातन्वन्ते रश्मिभिः ते भर्णो अद्य सर्वाभिरुचे जनायनस्कृधे यावो देवा सौर्ये रुचो गोष्वश्वेषु या रुचाः इन्द्राग्नेताभ्यः सर्वाभिरुचन्नो धत्त बृहस्पते रुचन्नो देहि ब्राह्मणेषु रुचज्ञराजसु नस्कृधे रुचं विश्वेषु शूद्रेषु मयि देहि रुचारुचम् तत्त्वायामि ब्रह्मणां वन्दमानस्तदाशास्ते यजमानो हविर्भिः हेळमानो वरुणेह बोध्युरोसज्ञ समान आयः प्रमोषेः स्वर्णघर्म स्वाहा स्वर्णार्क स्वाहा स्वर्णशुक्र स्वाहा
स्वर्णज्योतिस्वाहा स्वर्णसूर्यस्वाहा अग्नेयो नज्मिषवसा घृतेन दिव्यज्ञसोपर्णं वयसा बृहन्तम् तेन गमेम ब्रध्नस्य विष्टपज्ञस्वरुहान अधिनागामुत्तमम् इमौ ते पक्षा अजरोपततृणो याभ्याग रक्षाग्नस्य बहग्नस्यग्ने ताभ्यां पदेम सुकृता मुलोकं यत्र ऋषयो जग्मः प्रथमजाः पुराणाः इन्दुर्दक्षस्येन ऋता बाहिरण्यपक्षस्य कुनो भूरण्यो महान् सधस्थे ध्रुव आनिषत्व नमस्ते अस्त्वमाहिग्नसे दिवो मोर्धासे पृथिव्यानाभिरोर्गपामोषदीनाम् विश्वायुः सप्रधानमस्पथे विश्वस्य मोर्धन्नधितिष्ठसि स्रतः समुद्रे ते हृदयमप्स्वायो रपोधन्तो दधिम्भिन्त दिवस्पर्जन्यादन्तरिक्षात् पृथिव्यास्ततो न वृष्ट्या वा इष्टो यज्ञभृगोभिराशेर्दावसोभिः तस्य न इष्टस्य प्रेतस्य द्रवे नेहागमे अग्निरिष्टो यदा कोहूतत्समसुस्रोद्धृतो वा मनसो वा सम्भृतं चक्षुषो वा तदा न प्रेतसुकृता मुलोकं यत्र ऋषयो जग्मः प्रथमजा पुराणाः एतज्ञसदस्थपरिते ददामि यमावः अच्छेवधि जातवेदः अन्वागन्ता यज्ञपतिर्वो अत्र तज्ञस्म जानीत परमे व्योमन् एतञ्जानाथ परमे व्योमन् देवाः सदस्था मिदरूपमस्याम् यदा गच्छात् पथिभक्तवयानैरिष्टापूर्ते कृणवधाविरस्मै उद्बुध्यस्वाग्ने प्रतिजागृहीत्वमिष्टापूर्ते सज्ञसृजधामयञ्च अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदता ताज्ञसवितुर्वरेण्यस्य चित्रामाहं वृणे सुमतिं विश्वजन्याम् यामस्य कण्वो अदोहत्प्रपेनाग्सहस्रधारां वयस महीङ्गाम् विधेमते परमे जन्मन्नग्ने स्तोमे करारे सधस्थे यस्माद्योने रुधारे दायजेतं प्रत्वे हवेज्ञे जुहुरे समिद्धे प्रेध्वा अग्ने देदिः पुरोणोजस्रया शोर्म्यायवेष्ठा स्वाग्नशश्वन्त उपायन्ति वाजाः अग्ने तमद्य अग्ने त्वन्नो अन्तम उतत्राता शिवभावावरोध्याः तसोरग्निर्वसोश्रवा अच्छा नक्षेद्यमत्तमग्न रयिन्द्राः तन्त्वा चोतिष्ठदे दिव सुम्नाय नो नमे महे सखिभ्यः वार्त्राहत्याय शवस प्रतनाशाह्याय च इन्द्रत्वा वर्तयामसे सहदानुम्बुरोहोतक्षयन्तामहस्तमिन्द्रसम्पेन पुणारुम्
अभिवृत्रं वर्धमानं पियारुमपादमिन्द्र तवसा जगन्था विना इन्द्रमृधो जहिनी चायच्छभृतन्यतः यो अस्माभिदा सत्यधरङ्गमयतमः मृगो न भेमकोचरोगिरिष्ठा पारावदाजगन्धा परस्य सृगज्ञसज्ञसाय पविमिन्द्रतिग्भं विशत्रोऽन्ताह्लिविमृधो नुदस्व वैश्वानरो न ऊतय आप्रयाद्वपरावतः अग्निरुग्धेन वाहसा अग्निर्न सुष्ठुते रूपां पृष्ठो दिवे पृष्ठो अग्नपृथिव्यां पृष्ठो विश्वा ओषधिराविवेश वैश्वानरः सहसा पृष्ठो अग्नः स नो दिवासरिषस्पातु नक्तम् अस्यामतं कामामग्ने तपोति अस्यामारयज्ञर इव सुवीरम् अस्यामवाजमभिवाजयन्तोऽस्यामद्युम्नमजराजरन्ते रद्यरिमाहि कामामुत्तानहस्तानमसोपसद्यां यज्येष्ठेन मनसा यक्षिदेवानश्रेदुता मन्माना विप्रो अग्ने धामच्छदग्निरिन्द्रो ब्रह्मा देवो बृहस्पतिः सचेतसो विश्वे देवा यज्ञं प्रावन्तु न शुभे पुञ्जविष्टदासु षोण्ड्रङ्गप्पाहि शृणुधि गिराः रक्षातोकमुतत्मना स्वाद्वेन्त्वास्वादुना देव्रां देव्रेणामृतामृतेन मधोमते मधोमता सृजामे सग्ने सोमेन सोमो अस्यश्वेभ्यां पच्चस्व सरस्वत्यै पच्चस्व रायसूत्राम्ने पच्चस्व. ஓம் ஸ்ரீ மகாலட்சுமி நமஹ. தாயாருடைய திருக்கல்யாண மகோத்சவத்திலே அக்னி பிரதிஷ்டை ஹோமம் ஆகிய கைங்கரியங்களை செவித்தோம். இதோ இப்பொழுது மாங்கல்ய பூஜையை செவித்து கொண்டிருக்கிறோம். பகவான் எந்தெந்த அவதாரம் எடுத்தால் அதிலே தானும் அந்த பகவானுடனேயே சேர்ந்து அவதாரம் எடுப்பாள். அப்படி லக்ஷ்மி நரசிம்ம அவதாரம் எடுத்த அந்த எம்பெருமான் நரசிம்மர் இதோ லக்ஷ்மி தேவியை இங்கே அந்த கல்யாண உற்சவத்திலே நாம் சேவித்து கொண்டிருக்கிறோம். ஸ்ரீமத் பயோநிதே நிகேதன சக்கரபாணி போகேந்திர போகமணி புண்ணியமூர்த்தி யோகீச சாஸ்வத சரண்ய பவாப்தி போது லக்ஷ்மி நரசிம்மா மம தேஹி கராவலம்பம் என்று அந்த லக்ஷ்மி தேவியை சேவித்து கொண்டிருக்கிறோம். லக்ஷ்மி தேவியை பாரதியாக அடைந்தவனும் தேவர்களால் பூஜையை செய்வதற்கு ஏற்றவனும் சிந்து கம்பீர கடலை போல கம்பீர தோற்றமுடையவனே, பக்தர்களின் மீது தயை கொண்டவனே, கோட்டி சூரியர்களின் பிரகாசத்தை போல் இருப்பவனே, தாமரை புஷ்பங்களைப் போல் நேத்திரங்களை உடையவனே, ஹிரண்ய கசிப்பன் என்ற அரக்கனை சம்ஹரித்தவனே, புண்ணிய ஜனங்களை காப்பாற்றுபவனே, கரங்களில் சங்கு சக்கரங்களை ஏந்தியவனே, பக்த பிரகல்லாதனை கருணை பொழிந்தவனே, பாவங்களை எல்லாம் போக்குபவனே என்று அந்த லக்ஷ்மி நரசிம்மரை சேவித்து கொள்ளலாம். அப்படி அந்த நரசிம்மருடைய இடது தொடையின் மீது அமர்ந்து கொண்டு அருளாட்சி புரியும் அந்த லக்ஷ்மி தேவி இங்கே பத்மாவதியாக கொலுவிட்டிருந்து திருச்சானூரிலே எழுந்தருளி இதோ கல்யாண கோலத்திலே காத்து கொண்டிருக்கிறாள் அந்த பகவானுடைய திருக்கரத்தை பிடிப்பதற்காக. இப்படி ஒவ்வொரு நாளும் தாயாருடைய திருக்கல்யாண மகோத்சவம் இதோ மாங்கல்ய பூஜை முடிந்து மாங்கல்ய தாரணம் நடைபெற்றது.
मन्युरास्य मन्युं मयि धेहि सहोऽसि सहो मयि धेहि याघ्रं विशोचको भौमृगं च रक्षति शेनं पादत्रिनग्नसिंहग्नसेमं पात्वग्नहासः यदा पिपेषा मातरं पुत्रः प्रमोदितोऽधयम् एतत्तदग्न अनृणो भवाम्यहतौ पितरौ मयो सम्प्रचस्थसम्मा भद्रेण पृन्दा विप्रचस्थविमा पापेन पृन्दा श्रेयो वशीय आयत् सम्भूतं भूतं चित्रकेतु प्रभानाभान् सम्भान् ज्योतिष्मादिस्तेजस्वानाथमग्रस्तपन्नभितपन्न रोजमानः शोभमानः कल्याणः
विप्रतस्थसम्माः भद्रेण वृन्दा विप्रतस्थविमाः पापेन वृन्दा देवान् यज्ञमादम्बत भेषजं भिषजाश्विनाः वाचा सरस्वतेऽभिषगिन्द्रायेन्द्रियाणि दधतः दीक्षाये रोपज्ञसष्पाणि प्रायणे यस्य तोक्माने रयस्य रोपज्ञ सोमस्य लाजा सोमाग्ञशवो मधु आदित्यरूपं मासरं महावीरस्य नग्नहोः रूपमुपसदा मे तत्तिस्रो रात्रिस्वरासोत सोमस्य रूपं क्रेतस्य परेष्वत्परेषिच्यते अश्वेभ्यां दुग्धं भेषजमिन्द्रायेन्द्रज्ञ सरस्वत्या आसन्दे रूपज्ञ राजासन्दे वेद्ये कुम्भे सोराधाने अन्तार उत्तरवेद्यारूपङ्गारोतरोऽभिषग वेद्या वेदे समाप्यते बर्हिषा बर्हिरिन्द्रियम् योपेन योपाप्यते प्रणेतो अग्निरग्निना हव्यर्धानं यदश्विनाग्नेः द्रयत्सरस्वते इन्द्रायेन्द्रज्ञ सदस्कृतं पत्नेशालङ्गार्हपत्यः प्रेषाणाप्नोत्या प्रेर्यज्ञस्य प्रयाजभिरनुयाजान् षट्कारेभिराहुते पशुभिः पशूनाप्नोति पुरोल्लासैर्हवेज्ञस्य छन्दोभिः सामिधेनेर्यजाभिर्वषट्कोरान् धानाकारम्भः सक्तावः परे वापः पयोदधे सोमस्य रूपज्ञ हविष आमिक्षा वाजेनं मधु दानानाग्रूपं बदरङ्गोपवाकाकरम्भस्य पयसो रूपं यद्यवादध्नो रूपं कर्कन्धोने सोमस्य रूपं वाजेनग्न सौम्यस्य रूपमामिक्षा आश्रावयते स्तोत्र्या अप्रत्याश्रावो अणुरूपः यजते धायारूपं प्रागधाय यजामः अर्धर्चैरुग्धानाः ज्ञरूपं पदैराप्नोति निविदाः प्रणवै शस्त्राणाज्ञरूपं पयसा सोम आप्यते ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा
विनाव्यङ्कटेशं ननाथो ननाथः सदा व्यङ्कटेशं स्मरामि स्मरामि हरे व्यङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ